अथ सप्तषष्टितमः सर्गः। पूर्वजोऽप्युक्तमात्रस्तु लक्ष्मणेन सुभाषितम् सारग्राही महासारम् प्रतिजग्राह राघवः। स निगृह्य महाबाहुः प्रवृद्धम् रोषमात्मनः अवष्टभ्यधनुश्चित्रम् रामो लक्ष्मणमब्रवीत् किम् करिष्यावहे वत्स क्व वा गच्छाव लक्ष्मण केनोपायेन पश्यावः सीतामिह विचिन्तय। तम् तथा परितापार्तम् लक्ष्मणो वाक्यमब्रवीत् इदमेव जनस्थानम् त्वमन्वेषितुमर्हसि राक्षसैर्बहुभिः कीर्णम् नानाद्रुमलतायुतम् सन्तीह गिरिदुर्गाणि निर्दराः कन्दराणि च गुहाश्च विविधा घोरा नानामृगगणाकुलाः आवासाः किन्नराणाम् च गन्धर्वभवनानि च तानि युक्तो मया सार्धम् समन्वेषितुमर्हसि त्वद्विधा बुद्धिसम्पन्ना महात्मानो नरर्षभाः आपत्सु न प्रकम्पन्ते वायुवेगैरिवाचलाः इत्युक्तस्तद्वनम् सर्वम् विचचार स लक्ष्मणः क्रुद्धो रामः शरम् घोरम् सन्धाय धनुषिक्षुरम् ततः पर्वतकूटाभम् महाभागम् द्विजोत्तमम् ददर्श पतितम् भूमौ क्षतजार्द्रम् जटायुषम् तम् दृष्ट्वा गिरिशृङ्गाभम् रामो लक्ष्मणमब्रवीत् अनेन सीता वैदेही भक्षिता नात्र संशयः गृध्ररूपमिदम् व्यक्तम् रक्षो भ्रमति काननम् भक्षयित्वा विशालाक्षीमास्ते सीताम् यथा सुखम् एनम् वधिष्ये दीप्ताग्रैः शरैर्घोरैरजिह्मगैः इत्युक्त्वाभ्यपतद्द्रष्टुम् सन्धाय धनुषिक्षुरम् क्रुद्धो रामः समुद्रान्ताम् चालयन्निव मेदिनीम् तम् दीनदीनया वाचा सफेनम् रुधिरम् वमन् अभ्यभाषत पक्षी स रामम् दशरथात्मजम् यामोषधीमिवायुष्मन्नन्वेषसि महावने सा देवी मम च प्राणा रावणेनो भयम् हृतम् त्वया विरहिता देवी लक्ष्मणेन च राघव ह्रियमाणा मया दृष्टा रावणेन बलीयसा सीतामभ्यवपन्नोऽहम् रावणश्चरणे प्रभो विध्वंसितरथच्छत्रः पतितो धरणीतले एतदस्य धनुर्भग्नमेते चास्य शरास्तथा अयमस्य रणे रामभग्नः साङ्ग्रामिको रथः अयम् तु सारथिस्तस्य मत्पक्षनिहतो भुवि परिश्रान्तस्य मे पक्षौ छित्त्वा खड्गेन रावणः सीतामादाय वैदेहीमुत्पपात विहायसम् रक्षसा निहतम् पूर्वम् माम् न हन्तुम् त्वमर्हसि रामस्तस्य तु विज्ञाय सीतासक्ताम् प्रियाम् कथा गृध्रराजम् परिष्वज्य परित्यज्य महद्धनुः निपपातावशो भूमौ रुरोदसः लक्ष्मणः द्विगुणीकृततापार्तो रामो धीरतरोऽपि सन् एकमेकायने कृच्छ्रे निःश्वसन्तम् मुहुर्मुहुः समीक्ष्य दुःखितो रामः सौमित्रिमिदमब्रवीत् राज्यम् भ्रष्टम् वने वासः सीता नष्टामृतो द्विजः ईदृशीयम् मम लक्ष्मीर्दहेदपि हि पावकम् सम्पूर्णमपि चेदद्य प्रतरेयम् महोदधिम् सोऽपि नूनम् मम लक्ष्म्या विशुष्येत्सरिताम् पतिः नास्त्यभाग्यतरो लोके मत्तोऽस्मिन् सचराचरे येनेयम् महती प्राप्ता मया व्यसनवागुरा अयम् पितुर्वयस्यो मे गृध्रराजो महाबलः शेते विनिहतो भूमौ मम भाग्यविपर्ययात् इत्येवमुक्त्वा बहुशो राघवः सह लक्ष्मणः जटायुषम् च पस्पर्श पितृस्नेहम् निदर्शयन् निकृत्तपक्षम् रुधिरावसिक्तम् तम् गृध्रराजम् परिगृह्य राघवः क्व मैथिली प्राणसमागतेति विमुच्य वाचम् निपपात भूमौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 67तमः सर्गः।